एवं चतुर्दश जगन्मयताम् गतस्य पातालमीस तव पादतलं वदन्ती पादोर्द्वदेशमपि देवरसातलं ते गोल्पद्वयं खलु महातलमद्भुतात्मन् जङ्खे दलादलमदो सुतलं च जाननु किञ्चोरुभागयुगलं वितलातले द्वे क्षोणीतलं जगनमम्बरमङ्गनाभिः वक्षश्च चक्रनिलयस्तव चक्रपाणे ग्रीवामहस्तव मुखं च जनस्तपस्तु फालं शिरस्तव समस्तमयस्य सत्यम् एवम् जगन्मय तनो जगदाश्रितैरपि अन्यैर्निबद्धवपुषे भगवन् नमस्ते त्वद्ब्रह्मरन्ध्रपदमीश्वर विश्वकन्द चन्दांसि केशवघना स्तव केशपासाः उल्लासि चिल्लियुगलम् द्रुहिणस्य गेहम् पक्ष्माणि रात्रिदिवसौ सविता च नेत्रे च कटाक्ष मोक्षः कर्णौ दिसोऽस्वियुगलं तव नासिके द्वे लोभत्रपे च भगवन्तरोत्तरोष्ठौ तारागणाश्च रदनावश मनश्च दंश्रा मायाविलासहसितम् स्वसिनम् स्वसितम् समीरो जिह्वा जलम् वचनमीष शकुन्तपङ्क्तिः सिद्धादयः स्वरगणामुखरन्द्रमग्निः देवा भुजस्तनयुगम् तव धर्म पृष्टं त्वधर्म इह देव मनस्सुधांसुः अव्यक्तमेव हृदयाम्बुजमम्बुजाक्षा कुक्षः समुद्रनिवहा वसनं तु सन्ध्ये सेवः प्रजा प्रतिरसौ समित्रः श्रोणीस्थलं मृगगणा पदयोर्नकास्थे हस्त्युष्ट्रसैन्धवमुखागमनं तु कालः विप्रादिवर्णभवनं वदनाब्जबाहु चारूरु चारुरु युग्मचरणं करुणाम्भुदे संसार चक्रमयि चक्रधर क्रियास्ते वीर्यं महासुरगणोऽस्ति कुलानि शैलः नाड्याचरितसमुदयस्तरवश्च रोमा जेयादिदं वपुरनिर्वचनीय मे जा ईदृग्जगन्मयव पुस्तक कर्म भाजां स्मरणीयमाहुः तस्यान्तरात्मवपुषे विमलात्मने ते वातालयाधिप नमोऽस्तु निरुन्धिरोगान् नारयन गोविन्द नारायण